सहस्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तये च व्युक्तकेशाय च नमः सहस्राक्षाय च शतसन्पदे च नमो गिरिजाय च शिपिभिष्टाय च नमो मेघुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्गीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च दीर्घाय च नमः पूर्ण्याय चावस्कन्याय च नमः स्रोतस्याय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोध्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमो भज्याय च